अथ षष्टितमोऽध्यायः। तुलाराशेः स्वातिनक्षत्रस्य प्रथमचरणम्। शिव उवाच कान्यकुब्जे महादेवी राजाप्येको वसत्पुरा राजधर्मरतः शान्तः प्रजापालनतत्परः रुद्रधर्मेति विख्यातो भार्या तस्य प्रभावती। एकस्मिन् दिवसे देवी ब्राह्मणो भयपीडितः शरणं श्रावयामास। शरणार्थी द्विजोत्तमः तस्य भार्या महादेवी सुरूपा अप्यति सुन्दरी। राजपुत्रेण तस्यां तु गमनं मुग्धतः कृतम्। शरणं दत्तवान् राजा पुत्रस्नेहेन यन्त्रितः। एवं बहुगते काले नृपस्य मरणं यदा तदा यमाज्ञया दूतैः क्षिप्तो नरककर्दमे। 6 वर्षसहस्राणि नरके परिपच्यते। नरकात् ततो विनिष्क्रान्तः शूकरत्वं ततो लभत्। पुनः शृगालयोनिं च मानुषत्वं ततो गमत्। धनधान्यसमायुक्तो बहुज्ञो गुणवानपि पुनर्विवाहिता जाता पत्नी तस्य प्रभावती। पूर्वकर्मफला देवी तस्य पुत्रो न जायते। शरीरे सततं देवी ज्वरेणैव प्रपीडितम्। वातपित्तकफानां च सम्भूतस्याद्वयो गते। अस्य दानं शृणु त्वं हि यथा पापक्षयस्तथा। गृहावित्ताष्टमं भागं पुण्यकार्यं च कारयेत्। वापि कूपतडागानां जीर्णोद्धारो यदा भवत् तदा पापक्षयं यान्ति पूर्वजन्मसमुद्भवम्। विष्णोरराटमन्त्रेण जपं कुर्याद्विचक्षणः। दद्याद् गां वेदविदुषे सवत्सां चैव शोभने। वस्त्ररत्नसमायुक्तां घण्टाचामरभूषितां चन्द्रसूर्यग्रहे काश्यां स्नानं दानं समाचरेत्। निष्कत्रयसुवर्णस्य कमलं कारयेत् ततः ब्राह्मणाय वरारोहे प्रदद्यात् कमलं शुभम्। अपि वन्द्यां लभेत् पुत्रं चिरञ्जीविनमुत्तमम्। सर्वे रोगा क्षयं यान्ति नात्र कार्या विचारणा। इति षष्टितमोऽध्यायः।